श्री गणनायक अष्टकम्। एकदन्तं महाकायं तप्तकाञ्चनसनिभ्रमं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम्। मौञ्जीकृष्णजिनधरं नागयज्ञोपवीतिनं बालेन्दुविलसंमीलं वन्देऽहं गणनायकम्। अम्बिकाहृदयानन्दं मातृभिः परिपालितं भक्तप्रियं मदोन्मत्तं वन्देऽहं गणनायकम्। चित्ररत्नविचित्राङ्गं चित्रमाला विभूषितं चित्ररूपधरं देवं वन्देऽहं गणनायकम्। गजवक्त्रं सुरश्रेष्ठं कर्णचामरभूषितं पाशाङ्कुशधरं देवं वन्देऽहं गणनायकम्। मूषिकोत्तमारुह्य देवासुरमहाहवे योद्धुकामं महावीर्यं वन्देऽहं गणनायकम्। यक्षकिन्नरगन्धर्वसिद्धविद्याधरैः सदा स्तूयमानं महात्मानं वन्देऽहं गणनायकम्। सर्वविघ्नं करं देवं सर्वविघ्नं विवर्जितं सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकम्। गणाष्टकमिदं पुण्यं भक्तियोत्तरपठेन्नरा विमुक्तः सर्ववाप्यो रुद्रलोकं स गच्छति इति श्रीगणनायक अष्टकं सम्पूर्णम्। श्री स्वामी समर्थ।